स्वबद्भ्यां जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यां धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्धिने च वियुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च प्रविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आसवे च जराय च नमः शीघ्रियाय च सेभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो वर्वर्याय च खल्याय